नारसिंहनखा विश्वमुखा विश्वगुणोत्तमाः पान्तु मां परितो नादिदुःखसंसारदारणाः नारसिंहनखाश्चक्षुःशक्तयो विश्वदर्शनाः पापानन्त्यहतं दृष्ट्वा रक्षन्तु विविधाद्भयात् नारसिंहनखा विश्वश्रवणाः श्रोत्रशक्तयः श्रुत्वा ज्ञानमनाद्यन्तं कृत्वा पान्तु विबन्धनात् नारसिंहनखा विश्वभक्षणा मुखशक्तयः भुक्त्वा स्वाख्यं रसं नित्यं पालयन्तु गुणोत्कराः नारसिंहनखा विश्वाघ्राणनाघ्राणशक्तयः घ्रात्वा रमारसं भक्तान् पालयन्तु महत्तमाः नारसिंहनखा नेत्रशक्तयः सर्वदर्शनाः दृष्ट्वा मयार्पितं प्रीत्या पालयन्तु क्षुधार्दितान् नारसिंहनखाः कण्ठशक्तयो वेदधारकाः धृत्वा माला मया दत्ता रक्षन्तु विधिनार्चिताः नारसिंहनखाः स्वान्तशक्तयोऽनुग्रहात्मकाः गृहीत्वा स्मत्कृतं पुण्यमनुगृह्णन्तु शाश्वताः नारसिंहनखाश्चित्तशक्तयः करुणो